अथ षष्ठः सर्गः। पुनरेवाब्रवीत् प्रीतो राघवम् रघुनन्दनम् अयमाख्याति ते राम सचिवो मन्त्रिसत्तमः। हनुमान्यन्निमित्तम् त्वम् निर्जनम् वनमागतः लक्ष्मणेन सह भ्रात्रा वसतश्च वने तव। रक्षसापहृता भार्या मैथिली जनकात्मजा त्वया वियुक्ता रुदती लक्ष्मणेन च धीमता। अन्तरम् प्रेप्सुना तेन हत्वा गृध्रम् जटायुषम् भार्या वियोगजम् दुःखम् प्रापितस्तेन रक्षसा। भार्या वियोगजम् दुःखम् न चिरात् त्वम् विमोक्ष्यसे। अहम् तामानयिष्यामि नष्टाम् वेदश्रुतीमिव रसातले वा वर्तन्तीम् वा नभस्तले। अहमानीय दास्यामि तव भार्यामरिन्दमा। इदम् तथ्यम् मम वचस्त्वमवेहि च राघव। न शक्या सा जरयितुमपि सेन्द्रैः सुरासुरैः तव भार्या महाबाहो भक्ष्यम् विषकृतम् यथा। त्यज शोकम् महाबाहो ताम् कान्तामानयामि ते। अनुमानात्तु जानामि मैथिली सा न संशयः। ह्रियमाणा मया दृष्टा रक्षसा रौद्रकर्मणा। क्रोशन्ती राम रामेति लक्ष्मणेति च विस्वरम् स्फुरन्ती रावणस्याङ्के पन्नगेन्द्रवधूर्यथा। आत्मना पञ्चमम् माम् हि दृष्ट्वा शैलतले स्थितम् उत्तरीयम् तया त्यक्तम् शुभान्याभरणानि च तान्यस्माभिर्गृहीतानि निहितानि च राघव। आनयिष्याम्यहम् तानि प्रत्यभिज्ञातुमर्हसि। तमब्रवीत् ततो रामः सुग्रीवम् प्रियवादिनम् आनयस्व सखे शीघ्रम् किमर्थम् प्रविलम्बसे। एवमुक्तस्तु सुग्रीवः शैलस्य गहनाम् गुहाम् प्रविवेश ततः शीघ्रम् राघवप्रियकाम्यया। उत्तरीयम् गृहीत्वा तु सतान्याभरणानि च इदम् पश्येति रामाय दर्शयामास वानरः। ततो गृहीत्वा वासस्तु शुभान्याभरणानि च अभवद्बाष्पसमृद्धो नीहारेणेव चन्द्रमाः। सीता स्नेहप्रवृत्तेन स तु बाष्पेण दूषितः। हा प्रियेति रुदन् धैर्यमुत्सृज्यन्यपतत्क्षितौ हृदि कृत्वा स्वबहुशस्तमलङ्कारमुत्तमम्। निशश्वासभृशम् सर्पो बिलस्थ इव रोषितः अविच्छिन्नाश्रुवेगस्तु सौमित्रिम् प्रेक्ष्य पार्श्वतः। परिदेवयुतम् दीनम् रामः समुपचक्रमे पश्य लक्ष्मण वैदेह्या सन्त्यक्तम् ह्रियमाणया। उत्तरीयमिदम् भूमौ शरीराद्भूषणानि च शाद्वलिन्याम् ध्रुवम् भूम्याम् सीतया ह्रियमाणया। उत्सृष्टम् भूषणमिदम् तथा रूपम् हि दृश्यते। एवमुक्तस्तु रामेण लक्ष्मणो वाक्यमब्रवीत् नाहम् जानामि केयूरे नाहम् जानामि कुण्डले नूपुरे त्वभिजानामि नित्यम् पादाभिवन्दनात्। ततस्तु राघवो वाक्यम् सुग्रीवमिदमब्रवीत् ब्रूहि सुग्रीवकम् देशम् ह्रियन्ती लक्षिता त्वया। रक्षसा रौद्ररूपेण मम प्राणप्रिया हृता क्व वा वसति तद्रक्षो महद्यसदम् मम। यन्निमित्तमहम् सर्वान् नाशयिष्यामि राक्षसान् हरता मैथिलीम् येन माम् च रोषयता ध्रुवम्। आत्मनो जीवितान्ताय मृत्युद्वारमपावृतम् मम दयिततमाहृतावनाद्रजनिचरेण विमथ्ययेन सा। कथय मम रिपुम् तमद्य वैप्लवगपते यमसन्निधिम् नयामि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे षष्ठः सर्गः।